नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणपाठे भवतां स्वागतम्। अद्य 30+200तमः पाठः प्रारभ्यते। विगते पाठे चक्षिं व्यक्तायां वाचि इति धातोः सर्वेषु लकारेषु रूपाणि अस्माभिः निगदितानि। ततः अग्रे ग्रन्थः अस्ति अथ पृच्छ्यन्ता अनुदात्तेतः। इतः अग्रे अनुदात्तेतः धातवः सन्ति। कम आरभ्य कम यावत् उच्यते ईरगतौ कंपने च इत्यारभ्य पृच्छ्यन्ताः पृच्छ धातु पर्यन्तं ये धातवः ते सर्वे अनुदात्तेतः अतएव आत्मनेपदिनः सन्ति। अग्रे आयास्यति पृचि संपर्चने तत्पर्यन्तम् ईरगतौ कंपने च इत्यारभ्य यावन्तो धातवः सन्ति ते सर्वे अनुदात्तेतः सन्ति। अतः एतेषां धातूनां प्रयोगः आत्मनेपदे भवति। ईर् धातौ प्रक्रियायां कश्चन विशेषो नास्ति। सर्वधातुकेषु लकारेषु अदादिगणप्रयुक्तः शपो लुक् भविष्यति। अन्यानि रूपाणि तेषां साधन प्रक्रिया सैव वर्तते या पूर्वोक्ता। तेन रूपाणि वक्तव्यानि। ईर् धातोः लटि लकारे रूपाणि ईर्ते ईराते ईरते ईर्षे ईराथे ईर्ध्वे ईरे ईर्वहे ईर्महे। लिटि लकारे यतो हि धातुरयम् इजादिः गुरुमान् वर्तते अतः इजादेश्च गुरुमतो नृच्छः इति लिटि आम् प्रत्ययो भवति। आमः इति सूत्रेण लिटो लुग् भवति। क्रेलिट् भोलिट् अश्लिट् एतेषाम् अनुप्रयोगो भवति। यतो हि प्रकृतिभूतो धातुः आत्मनेपदी वर्तते अतः अनुप्रयुज्यमानात् क्रियः अपि आत्मनेपदम् एव भवति। आम् प्रत्ययवत् क्रियोनुप्रयोगस्य इति सूत्रेण। तेन लिटि लकारे ईर् धातोः क्रीलिट् इत्यनुप्रयोगपक्षे रूपाणि भवन्ति। ईराञ्चक्रे ईराञ्चक्राते ईराञ्चक्रिरे ईराञ्चक्रिषे ईराञ्चक्राथे ईराञ्चक्रिढ्वे ईराञ्चक्रे ईराञ्चक्रिवहे ईराञ्चक्रिमहे। भूलिट् इत्यनुप्रयोगपक्षे इरां बभूव इत्यादि रूपाणि भवन्ति। अश्लिट् इत्यनुप्रयोगपक्षे इरामास इरामासतु इत्यादीनि रूपाणि भवन्ति। अग्रे लुटि लकारे धातुरयं सेट् वर्तते अतः तासः इडागमे रूपाणि भवन्ति। ईरिता ईरितारौ ईरितारः ईरितासे ईरितासाथे ईरिताद्वे ईरिताहे ईरितास्महे ईरितास्महे। एवमेव लृटि स्यस्य इडागमे इटः इकारात् परस्य स्यस्य सकारस्य मूर्धन्यादेशे रूपाणि भवन्ति। ईरिष्यते ईरिष्येते ईरिष्यन्ते ईरिष्यसे ईरिष्येथे ईरिष्यध्वे ईरिष्ये ईरिष्यावहे ईरिष्यामहे।
लोटी लड्बत् विशेषकार्याणि आमेतः इति एकारस्य आमादेशः सवाभ्यां वामौ सकारात् परस्य एकारस्य वकारादेशः वकारात् परस्य एकारस्य अमादेशः एत ऐ एकारस्य ऐकारादेशः आडुत्तमस्य पिच्च इति आडागमः। उत्तम पुरुषे प्रत्ययानाम् आडागमो भवति तेन रूपाणि भवन्ति। लोटी लकारे ईर्ताम् ईराताम् ईरताम् ईर्ष्व ईराथाम् ईर्ध्वम् ईरै ईरावहै ईरामहै। लङि आडागमे आटश्च इति वृद्धौ आकारस्य इकारस्य च उभयोः स्थाने वृद्धिः ऐकारो भवति तेन रूपाणि भवन्ति ऐर्त ऐराताम् ऐरताम् ऐर्थाः ऐराथाम् ऐर्ध्वम् ऐरि ऐर्वहि ऐर्महि। विधिलिंगी यथा पूर्वम् उक्तं स्यूटः सुटश्च सकारस्य लोपो भवति वलि इयः यकार लोपोपि भवति। अजादौ प्रत्यये अथवा बल परत्वाभावे यकारः श्रूयते तेन रूपाणि सन्ति ईरीत ईरीयाताम् ईरीरन् ईरीथाः ईरीयाथाम् ईरीध्वम् ईरीय ईरीवहि ईरीमहि। आशीर्लिंगी स्यूटः इडागमे ईरिशिष्ट ईरिषीयास्ताम् ईरिशीरन् ईरिशिष्ठाः ईरिषीयास्ताम् ईरिषीध्वम् ईरिषेढ्वम्। रेफः इण् वर्तते ततः परः इट् इकारः ततः परस्य लुङः ध्वमः धकारस्य विकल्पेन विभाषेत इति सूत्रेण डत्वं भवति। अग्रे अग्रे कुत्र उत्तम पुरुषे रूपाणि कानि रूपाणि कस्य लकारस्य रूपाणि उच्यन्ते शीर्लिंग रूपाणि उच्यन्ते। पुनः उच्यताम् ईरिशिष्ट ईरिषीयास्ताम् ईरिशीरन् ईरिशिष्ठाः ईरिषीयास्ताम् ईरिषेढ्वम् ईरिषेध्वम् ईरिषीय ईरिषीवहि ईरिषीमहि। अग्रे लुङि लकारे आडागमे आटश्च इति वृद्धौ सिचः इडागमे षत्वे ष्टुत्वे ऐरिष्ट ऐरिषाताम् ऐरिषत ऐरिष्ठाः ऐरिषाताम् ऐरिढ्वम् ऐरिषि ऐरिष्वहि ऐरिष्महि। अग्रे लृङि लकारे ऐरिष्यत ऐरिष्येताम् ऐरिष्यन्त ऐरिष्यथाः ऐरिष्येताम् ऐरिष्यध्वम् ऐरिष्ये ऐरिष्यावहि ऐरिष्यामहि। अस्मात् ईर् धातोः एव प्र इत्युपसर्गपूर्वकात् प्रेरणा इति प्रयोगः जायते तृतीय प्रत्यये। प्रेरितं प्रेरितः त्रिषु लिङ्गेषु प्रेरिता सम्प्रेरितः समीरः समीरणं समीरणा समीरयति निजन्तस्य रूपं प्रेरयति निजन्तस्य रूपम्। ईर् धातोः णिचि इरि इति रूपम् इरि धातोः ईरयति इति प्रयोगः। तत्र प्र इत्युपसर्गयोगे प्रेरयति सम् इत्युपसर्गयोगे समीरयति। कंपनम् अर्थः वर्तते गतिश्च अर्थः वर्तते। एवं प्रकारेण ईर् धातोः रूपाणि
सर्वेषु लकारेषु उक्तानि। अग्रे ईड धातुः वर्तते। ईड स्तुतौ, स्तुतौ अर्थे ईड धातुः। अस्य ईड धातोः प्रयोगः शब्दरत्नकारेण तत्र भवता हरिदीक्षितेन प्रौढमनोरमायाः टीकायां शब्दरत्ने कृतः मङ्गलाचरणे। शेषविभूषणमीडे शेषाशेषार्थलाभाय दातुं सकलमभीष्टं फलमीष्टे यत्कृपा दृष्टि। ईष्टे इत्यपि अग्रे आगच्छति धातुः। ईश ऐश्वर्ये तस्य धातोः प्रयोगः। ईडे इति प्रयोगः ईद धातोः लटि लकारे उत्तमपुरुषैकवचने। अस्य धातोः लटि रूपाणि भवन्ति प्रथमपुरुषैकवचने लटि लटः स्थाने तादेशे शपि शपो लुकि तस्य टेः अकारस्य एत्वे ईड ते डकार योगे तकारस्य ष्टुत्वे ईड ते डकारस्य खरिच इति चर्त्वे तकारे रूपं भवति ईट्टे। द्विवचने आतामि बहुवचने झ झस्यादादेशे तत्र डकारः एव श्रूयते। एवं च प्रथमपुरुषे रूपाणि सन्ति ईटे ईडाते ईडते। मध्यम पुरुषे थासी थासः स्थाने से इति आदेशे मध्यम पुरुष बहुवचने ध्वमि ध्वमहटे एत्वे धिवे इति रूपे जाते। तयोः इडागम विधानाय सूत्रं वर्तते। सूत्रे वर्तेते, द्वे सूत्रे स्तः। तत्र प्रथमं सूत्रमस्ति ईशः से, द्वितीयमस्ति ईडजनोर्ध्वे च। ईशः से इत्यत्र पदद्वयम्, ईडजनोर्ध्वे च इत्यत्र पदत्रयम्। ईशः इति पंचम्येकवचनान्तं, से इति लुप्तप्रथमैकवचनान्तं, ईडजनोर्ध्वे च इति सूत्रे ईडजनोः इति षष्ठी द्विवचनान्तं, द्वे इति लुप्तप्रथमैकवचनान्तं च इति अव्ययम्। द्वयोः सूत्रयोः एकीकरणेन अनयोः सूत्रयोः अर्थो जायते ईषीड् जनां से द्वे शब्दयोः सार्वधातुकयो रिट् स्यात्। ईश धातोः परस्य ईड धातोः परस्य जन धातोश्च परस्य से खासः स्थाने मध्यम पुरुषैकवचने यः से इति आदेशः खासः से इति सूत्रेण तस्य से इत्यस्य किंच द्वे मध्यम पुरुष बहुवचने ध्वमः टेः एत्वे कृते यद्वे इति रूपं जातं। तस्य द्वे प्रत्ययस्य सार्वधातुकसंज्ञकस्य से इत्यस्य सार्वधातुकसंज्ञकस्य द्वे इत्यस्य अयम् इडागमः। न तु आर्धातुकस्य। अत्र आर्धातुकस्य बलादेः इति सूत्रात् आर्धातुकस्य इति अनुवृत्तं नास्ति, अपि तु इडत्यर्तिव्ययतीनाम् इति सूत्रात् इट् इति पदम् अनुवृत्तम्। किंच रुदादिभ्यः सार्वधातुके इति सूत्रात् सार्वधातुके इति पदम् अनुवृत्तम्। तत्र सार्वधातुके इत्यत्र सप्तम्याः विभक्ति विपरिणामेन षष्ठी क्रियते। अतः सार्वधातुकस्य से इत्यस्य सार्वधातुकस्य च द्वे इत्यस्य अर्थात् सार्वधातुकयोः श्वे से द्वे प्रत्यययोः इडागमो भवति। कुत्र भवति? यत्र इमौ प्रत्ययौ
ईश धातोः परौ ईड धातोः परौ अथवा जन धातोः परौ भवतः। द्वयोः सूत्रयोः संहत्य अर्थः कृतः। तत्र प्रश्नो जायते, द्वयोः सूत्रयोः मिश्रणेन एकमेव सूत्रं करणीयम्। ईषीड् जनां चेद्द्वयोः एवं प्रकारेण एकमेव सूत्रं क्रियतां। किमर्थं पृथक् पृथक् सूत्रद्वयं कृतं? तत्र आशंकां मनसि निधाय समाधानम् आचार्येण उच्यते योग विभागो वैचित्र्यार्थः। वैचित्र्यं किमपि दर्शयितुं तत्र भगवता सूत्रकारेण पृथक् पृथक् एते सूत्रे रचिते। किं वैचित्र्यं? वैचित्र्यमिदं यत् ईशः से इति सूत्रे से इति यत् पदं तत्पदस्य अनुवृत्तिः कर्तव्या ईडजनोर्ध्वे च इति सूत्रे। ईडजनोर्ध्वे च इति सूत्रेण से इत्यस्यापि द्वे इत्यस्यापि उभयोः प्रत्यययोः इडागमो भवति। किंच ईडजनोर्ध्वे च इत्यत्र यः द्वे शब्दः तस्य परस्मात् पूर्वस्मिन् अपकर्षो भवति। ईशः से इत्यत्र अपकर्षणं वा कर्तव्यं। तेन ईशः से इति सूत्रेणापि ईशधातोः परस्य केवलस्य से इत्यस्य न, अपितु से प्रत्ययस्यापि द्वे प्रत्ययस्यापि उभयोरपि प्रत्यययोः इडागमो भवति। इदम् अर्थकरणे किमपि वैचित्र्यं तद् वैचित्र्यं द्योतयितुं स्वतन्त्रेच्छेन आचार्येण महर्षिणा एवं पृथक् पृथक् द्वे सूत्रे सूत्रिते। अर्थस्तु द्वयोः संहत्यैव कर्तव्यः। सः अर्थः संजातः ईशधातोः ईडधातोः जनधातोश्च परयोः स्वे द्वे इति सार्वधातुकसंज्ञकयोः प्रत्यययोः इडागमो भवति। तो सार्वधातुकसंज्ञकाः प्रत्ययाः कुत्र कुत्र सन्ति? लटि लोटि लङि। विधिलिङि तु स्युडागमो भवति। एवं च लटि लकारे मध्यम पुरुषैकवचने स्ये इत्यस्य इडागमः, बहुवचने द्वे इत्यस्यापि इडागमो भवति। तेन मध्यम पुरुषैकवचने रूपं किं भवति? ईडिशे। मध्यम पुरुष बहुवचने ईडिद्ध्वे। मध्यम पुरुष द्विवचने तु आथामि टेः एत्वे ईडाथे। एवं च मध्यम पुरुषे त्रिषु वचनेषु रूपाणि जातानि ईडिशे ईडाथे ईडिद्ध्वे। उत्तम पुरुषे ईडे ईड्वहे ईड्महे। एवं च त्रिषु अपि पुरुषेषु सर्वाणि रूपाणि जातानि। लटि लकारे ईड् धातोः रूपाणि सन्ति ईट्टे ईडाते ईडते ईडिशे ईडाथे ईडिद्ध्वे ईडे ईड्वहे ईड्महे। ईडे इत्यस्य प्रयोगः तत्र पद्ये मङ्गलाचरणे कृतः। अग्रे लिटि लकारे अयमपि धातुः ईड् धातुः इत्यादि गुरुमान् वर्तते, अतः आम् प्रत्ययो भवति। आमः परस्य लिटः लुग् भवति। क्रीलिट् भूलिट् अस्लिट् इत्येतेषाम् अनुप्रयोगो भवति, अतः रूपाणि भवन्ति। क्रीलिट् इत्यनुप्रयोगपक्षे ईडाञ्चक्रे, भूलिट् इत्यनुप्रयोगपक्षे इडां बभूव, अस्लिट् इत्यनुप्रयोगपक्षे इडामास। लुटि तासः इडागमे ईडिता ईडितारौ ईडितारः ईडितासे ईडितासाते ईडिताद्वे ईडिताहे ईडितास्महे ईडितास्महे।
लिटि स्यस्य इडागमे षत्वे इडिष्यते इडिष्येते इडिष्यन्ते इडिष्यसे इडिष्यते इडिष्यद्वे इडिष्ये इडिष्यावहे इडिष्यामहे। लोटि लडबत तत्रापि से द्वे अनयोः इडागमो भविष्यति। यद्यपि से इत्यस्य एकारस्य शबाभ्यां वामौ इति वो आदेशो भवति, ध्वमः एकारस्य अमादेशो भवति। मध्यम पुरुषैक वचने स्व इति प्रत्ययः, मध्यम पुरुष बहुवचने ध्वम इति प्रत्ययः, तयोरपि इडागमो भवति। तत्र प्रश्नो न विधेयः यत् इडागमस्तु विहितः से इत्यस्य द्वे इत्यस्य च। लोटि लकारे स्व इत्यस्य ध्वम इत्यस्य इडागमः कथं भविष्यति? किं प्रश्नः करिष्यते? अस्ति प्रश्नस्य अवसरः? यदि प्रश्नः अस्ति तर्हि तस्य समाधानं किमस्ति? एकदेश विकृत मनन्यवत्। से इत्यस्य एकदेश विकारेण स्व इति रूपं जातम् एकारस्य वकारादेशे, एवं द्वे इत्यस्य एकदेश विकारेण ध्वम इति रूपं जातम्। तत्र एकदेश विकृतस्यापि ग्रहणं भवति, यतोहि एकदेशेन यद् विकृतं तत् अन्यवत् न भवति। अन्यवदपि न भवति तर्हि अन्यत् कथं स्यात्? अतः एकदेश विकृतन्यायेन स्व ध्वम अनयोः प्रत्यययोः लोटि लकारे भवति इडागमः। तदुक्तं ग्रंथकारेण एकदेश विकृतस्य अनन्यत्वात् ईडिष्व ईडिध्वम लोटि लकारे। सर्वाणि रूपाणि लोटि लकारे ईट्टाम ईडाताम ईडताम ईडिष्व ईडाथाम ईडिध्वम ईडै ईडावहै ईडामहै। लङि लकारे सेतु वर्तते एव न, तत्र थासः एव श्रवणं भवति। थासः स्थाने यः से आदेशः स तु टित्सु एव लकारेषु भवति। लङ् अस्ति ङित्, तत्र से आदेशस्तु भवति एव न, अतः तस्य तु थासस्तु इडागम प्रसंगो नास्ति। से इत्यस्य इडागमो विहितः, तो से अस्ति आदेशः। आदेशस्य विहितं यत् कार्यं तत् प्रकृतेर् न भवति, तस्य प्रकृतेः थासो न भविष्यति। एवमेव द्वे इत्यस्य इडागमो विहितः। अत्र तु लङि लकारे द्वे नास्ति, किमस्ति? ध्वम। ध्वम इति प्रकृतिरस्ति, तस्यैव अमः एत्वे कृते द्वे इति रूपं जायते। तद्वे इति विकृतिग्रहणे तस्य प्रकृतेः ध्वमः ग्रहणं नास्ति। अतः लङि लकारे थासः अपि ध्वमः अपि इडागमो नास्ति। अतः लङि रूपाणि भवन्ति कानि? ऐट्ट ऐडाताम् ऐडत ऐट्ठाः ऐडाथाम् ऐढ्वम् ऐडि ऐडुवहि ऐडुमहि। विधिलिङि ईडित ईडियाताम् ईडिरन् ईडिथाः ईडियाथाम् ईडिध्वम् ईडिय ईडिवहि ईडिमहि। आशीर्लिङि ईडिशिष्ट ईडिशियास्ताम् ईडिशिरन् ईडिशिष्ठाः ईडिशियास्थाम् ईडिशिध्वम् ईडिशीय ईडिशिवहि ईडिशिमहि। लुङि आडागमे आटश्च इति वृद्धौ ऐडिष्ट ऐडिशाताम् ऐडिशत ऐडिष्ठाः ऐडिशाथाम् ऐडिध्वम् ऐडिध्वम् रूपद्वयम्। ऐडिशि ऐडिष्वहि ऐडिष्महि। लृङि ऐडिष्यत ऐडिष्येताम् ऐडिष्यन्त ऐडिष्यथाः ऐडिष्येथाम् ऐडिष्यध्वम् ऐडिष्ये ऐडिष्यावहि ऐडिष्यामहि।
विकृतिग्रहणेन प्रकृतेरग्रहणात् ऐढ्वं लङि लकारे ध्वमः इडागमस्य अभावे हेतुम् आह द्वे इति विकृतिग्रहणम् अस्ति तेन विकृतिग्रहणेन तस्य प्रकृतेः ध्वमः ग्रहणं भवितुं नार्हति अतः ध्वमः प्रकृतिभूतस्य इडागमो न भवति। लोटि लकारे यः ध्वं वर्तते स तु विकृतेः विकृतिः वर्तते। ध्वम इति प्रकृतिः तस्य टेः एत्वे द्वे इति विकृतिः तस्य ग्रहणं वर्तते सूत्रे ईडजनोर्द्वे च इत्यत्र। तस्य द्वे इत्यस्यापि वकारात् परस्य एकारस्य अमादेशे ध्वम इति विकृतिः अस्ति अतः तस्य ग्रहणं भवति। प्रकृतिग्रहणेन विकृतेर्ग्रहणं भवति एकदेशविकृतस्य अनन्यत्वात् किन्तु विकृतिग्रहणेन प्रकृतेर्ग्रहणं न भवति। अतः लङि इडाभावे ऐढ्वम् इति रूपम्। अग्रे अस्ति ईश ऐश्वर्ये। अस्य धातोः रूपाणि अग्रिमे पाठे वक्ष्यन्ते। भवतु अत्र पाठविरामः। ओम शान्ति शान्ति शान्ति।